अस्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्ति समन्वितम्। अद्य पंचतंत्र कक्षायां सर्वेभ्यः स्वागतम्। यदा वयं गतसप्ताहे वयम् एकां कथां दृष्टवन्तः। सा कथा आसीत् यदा कृष्णसर्पकनकसूत्रकथा इति कृष्णसर्पकनकसूत्रकथा इति आसीत्। विषयः एवं चलति। किञ्चित् निमिषद्वये पूर्वपीठिकां कथयामि। एवमस्ति, वयं जानीमः पिङ्गलको नाम सिंहः, सञ्जीवको नाम वृषभः, तयोः मैत्री। सः मृगधर्मं परित्यज्य सः मानवधर्मं स्वीकृतवान् सञ्जीवकेन सह मैत्र्या। इत्युक्ते सः अन्येषां मृगाणां जन्तूनां हननादिकं त्यक्तवान्। एवम् एतयोः द्वयोः मध्ये मैत्री जाता। पिङ्गलकस्य मन्त्री करटकदमनकौ पूर्वं तौ निष्कासितौ आस्तां पुनः कथञ्चित् राजगृहं प्रत्यागतौ। परन्तु पिङ्गलक सञ्जीवकयोः मैत्रीकारणेन एतयोः पुनरपि इदानीं बहिष्कारः जातः। तर्हि तयोः द्वयोः मध्ये चर्चा चलति। पिङ्गलक सञ्जीवकयोः मित्रभेदः कथं करणीयः इति। तस्मादेव एतस्य तन्त्रस्य नामैव मित्रभेदः इति अस्ति। तर्हि तयोः द्वयोः पिङ्गलक सञ्जीवकयोः मैत्री मित्रभेद निमित्तं किं कर्तुं शक्यते इति एतयोः द्वयोः मध्ये चर्चा चलति, करटकदमनकयोः मध्ये। तत्र एवमस्ति, दमनकस्य महान् आत्मविश्वासः, परन्तु करटकस्य तथा विश्वासः नास्ति। सः तु किञ्चित् सर्वदा शङ्कितः अस्ति। अर्थात् कथं भवेत्, एतयोः मध्ये एतेषां षड्यन्त्रं चलति वा न वा इत्यादि विषये करटकस्य सर्वदा संशयः। दमनकस्य महान् आत्मविश्वासः, अर्थात् एतत् कर्तुं शक्यते इति। तर्हि तदाधारेण इदानीं दमनकः करटकं विश्वसितुं प्रयत्नं करोति। निश्चयेन बुद्धिबलेन एतयोः द्वयोः मैत्रीं वयं नाशयितुं शक्नुमः, एतयोः मैत्रीं विश्लेषयितुं शक्नुमः इति। तर्हि तदर्थं श्रमः चलति। तत्र करटकः यदा काककनकसूत्र तत्कथानन्तरम् इदानीम् एवं वयं समापितवन्तः। गतदिवसे अस्माकं विषयः अत्र आगतः। तत्र वयं पश्यामः, यदा यस्य बुद्धिबलं तस्य निर्बुद्धेस्तु कुतो बलं, वने सिंहो मदोन्मत्त शशकेन निपातितः इति एक कथासूत्रं वयं गतसप्ताहे दृष्टवन्तः। यस्य बुद्धिबलं तस्य निर्बुद्धेस्तु कुतो बलं, वने सिंहो मदोन्मत्त शशकेन निपातितः। वने मदोन्मत्तः सिंहः शशकेन निपातितः इति एकां कथातन्तुं वयं गतसप्ताहे दृष्टवन्तः। इदानीम् अग्रे सा कथा। दमनकः वदति, दमनकस्य कथनमस्ति, वने
कश्चन वने कश्चन मदोन्मत्तः सिंहः एकेन दुर्बलेन शशकेन बुद्ध्या निपातितः। तर्हि दमनकः पृच्छति, कर्णकः पृच्छति, एकनिमेषः, क्षम्यताम्, एकनिमेषः। वने सिंह अस्तु नाम तत्र सः पृच्छति, अरे कथम् एतत् जातं, कथम् एतत् अभवत्, कथं सिंहः शशकेन मारितः इति पृच्छति। तर्हि सा कथा इदानीम् आरभते। करटकः आह, कथम् एतत्, सः आह इत्युक्ते दमनकः उक्तवान्। किं दमनकः उक्तवान्? सिंह शशक कथां वक्तुम् आरभते। अत्र सिंह शशक कथा इति अस्ति। कस्मिंश्चित् वने भासुरको नाम सिंहः प्रतिवसति स्म। तत्र स्पष्टं कस्मिंश्चित् वने भासुरकः इति कस्यचित् सिंहस्य नाम, सः निवसति स्म। अथ असौ वीर्यातिरेकात् नित्यमेव अनेकान् मृगान् शशकादीन् व्यापादयन् उपरराम न उपरराम इति। अथ असौ वीर्यातिरेकात् अर्थात् तस्य अधिक वीर्यमासीत्, वीर्य अतिरेकमस्ति। तेन कारणेन सः किं कृतवान्? नित्यमेव अनेकान् मृगान् शशकादीन् व्यापादयन् न उपरराम। सः विराममेव न कृतवान्, विरतः एव न अभवत्। प्रतिदिनं तस्य वस्तुतः भोजनार्थं यदा आवश्यकं बुभुक्षानिवारणार्थं मारणं भवति, तद् वने नियमः। परन्तु एषः तथा न, एषः वीर्यातिरेकात् नित्यमेव अनेकान् मृगान् हरिणान् शशकादीन् व्यापादयन् न उपरराम। सः निवृत्तः एव न जातः, ततः विरतः एव न भवति स्म। अथ एतेन श्रान्ताः अन्ये जन्तवः, अर्थात् अन्येद्युः तत्र तद्वनजाः सर्वे सारंग वराह महिष शशकादयः मिलित्वा तम् अभ्युपेत्य प्रोचुः। यदा एते सर्वे जन्तवः श्रान्ताः जाताः, श्रान्ताः ते किं कृतवन्तः? एते सर्वे श्रान्ताः भूत्वा ते सर्वे मिलित्वा, सारङ्गः आसीत्, तत्र हरिणः, वराहः आसीत्, महिषः आसीत्, शशकः आसीत्, एते सर्वे मिलित्वा तम् अभ्युपेत्य भासुरकस्य समीपं गत्वा प्रोचुः, उवाच, ऊचतुः ते ऊचुः। किम् उक्तवन्तः? स्वामिन्, किम् अनेन सकलमृगवधेन नित्यमेव, यतः किं भवति, तव एकेनापि मृगेण तृप्तिः भवति, तत् क्रियताम् अस्माभिः सः समयधर्मः इति। अरे भवान् किम् अनेन सकलमृगवधेन, भवान् किमर्थम् एवं सकलमृगाणां हननं करोति? अत्र किम् अनेन, तेन किं प्राप्नोति? किम् अनेन सकलमृगवधेन नित्यमेव? यतः तव एकेनापि मृगेण तृप्तिः भवति। अरे एकेन मृगेणापि भवतः तृप्तिः भवति प्रतिदिनं, तर्हि वयम् एवं कुर्मः, तत् क्रियताम् अस्माभिः सह समयधर्मः। समयधर्मः इत्युक्ते एग्रीमेण्ट् इत्यर्थः। समयधर्मः इति द्वयोः मध्ये यद् एग्रीमेण्ट् भवति तस्य समयधर्मः इति उच्यते। समयधर्मः इति वा अथवा समयसारिणी इति, टैम् टेबल् इति वा अर्थः भवति। तर्हि तत् क्रियताम् अस्माभिः सह समयधर्मः, अस्माभिः सह एवं
समयधर्मं करोतु भवान् इत्युक्ते अद्य प्रभृति तव अद्य प्रभृति कथमस्ति तव अत्र उपविष्टस्य जातिक्रमेण प्रतिदिनम् एकः मृगः भक्षणार्थं समेष्यति। अर्थात् अद्य आरभ्य भवान् अत्र उपविष्टः एव भवतु, भवता इतस्ततः गन्तव्यं नास्ति। भवतः समीपं प्रतिदिनम् एकः मृगः स्वयमेव भक्षणार्थम् अभ्युपगच्छति, समेष्यति। समेष्यति इति समीपम् आगच्छति, भवतः समीपम् आगच्छति, तत्र भोजनार्थम् आगच्छति। तेन किं भवति, भवतः श्रमः अपि नास्ति, अस्माकं भयमपि नास्ति इति वयम् एकं समयधर्मं कुर्मः इति अन्ये सर्वे जन्तवः मिलित्वा एतस्य भासुरकस्य पुरतः निवेदनं कृतवन्तः। एवं कृते तव प्राणयात्रा क्लेशं विनापि भविष्यति। अर्थात् भवतः उपजीवनम्, अर्थात् प्राणयात्रा इत्युक्ते उपजीवनम् इत्यर्थः। एवं क्रियते कष्टे भवतः भोजनव्यवस्था क्लेशं विनापि भविष्यति। विना क्लेशं भवति, भवतः पुरतः सर्वदा कोऽपि आगच्छति, विना भविष्यति। अस्माकं च पुनः सर्वोच्छेदः न स्यात्। अनन्तरम् अत्र जन्तूनाम्, अत्र वने येषां मृगाणां सर्वोच्छेदः अपि न भवति। इत्युक्ते अन्यथा किं भवति, किञ्चित् कालानन्तरं वने पुनः जन्तवः एव न भवन्ति, भवान् एवमेव मननं करोति चेत्। अस्माकं च पुनः सर्वोच्छेदो न स्यात्, तदेष राजधर्मः अनुष्ठीयताम् इति। अर्थात् भवान् राजधर्मानुष्ठानं करोतु इति। एषः राजधर्मः अस्ति। प्रजानामपि सुखं द्रष्टव्यमस्ति, एषः राजधर्मः अस्ति। तर्हि तद् द्रष्टव्यमिति, भवान् एतम् अनुसरतु इति अस्ति। अर्थात् राजधर्मः अनुष्ठीयताम् इति शशकः एते सर्वे जन्तवः मिलित्वा तं कं यदा राजानं एतं भासुरकं सिंहम् उक्तवन्तः। तदनन्तरं ते वदन्ति उक्तं च, तत्र ते अत्र किञ्चित् राजधर्मविषये अग्रे प्रतिपाद्यन्ते। अर्थात् केचन श्लोकाः सन्ति, एतद् वस्तुतः महत्वपूर्ण, अर्थात् तदेव अत्र वक्तुं सः पञ्चतन्त्रकारः इच्छति। तत्र प्रथमः श्लोकः, शनैः शनैश्च यो राज्यम् उपभुङ्क्ते यथा बलं रसायनमिव प्राज्ञः स पुष्टिं परमां व्रजेत् इति अस्ति। किं शनैः शनैश्च यो राज्यम् उपभुङ्क्ते यथा बलं रसायनमिव प्राज्ञः स पुष्टिं परमां व्रजेत् इति। रसायनमिव क्ष्माप इति अत्र अस्ति, प्राज्ञः इति तत्र पाठभेदः अस्ति। तत्र एवमस्ति, तत्र यदा राजा किं करणीयं, शनैः शनैः राज्यम् उपभुङ्क्ते यथा बलं। स्वशक्त्यनुसारं राजा शनैः शनैः, यः राजा राज्यम् उपभुङ्क्ते, अर्थात् राज्यस्य उपभोगं करोति, तर्हि किं भवति, रसायनमिव प्राज्ञ स पुष्टिं परमां व्रजेत् इति। रसायनमिव सः किं भवति, रसायनस्य सेवनमिव। रसायनस्य सेवनं नाम, रसायनस्य सेवनम् एकदिनम् एकभरणिपरिमितं रसायनं खादति चेत् कोऽपि लाभः नास्ति। तत्र कथं करणीयं, शनैः शनैः स्वीकरणीयम् अस्ति। एवं रसायनस्य सेवनम् इव यदि करोति शनैः शनैः, तर्हि तत्र किं भवति, तद् पुष्टिं परमां पुष्टिं व्रजेत् इति। तत्र तस्य परमां पुष्टिं व्रजेत्, तस्य राज्यं परमां पुष्टिं व्रजेत् इति अस्ति। अर्थात् राजा पुष्टिं प्राप्नोति यदि मन्दं मन्दं तस्य उपभोगं करोति चेत्। तद्वदति, शनैः शनैश्च यो राज्यम् उपभुङ्क्ते यथा बलं रसायनमिव प्राज्ञः स पुष्टिं परमां व्रजेत्। सः किं भवति, परमां पुष्टिं व्रजेत् इति। अत्यन्तं महत्वपूर्णम् एतद् प्राप्नोति इत्यर्थः तत्र। तदनन्तरं पुनः अग्रे वदति, तत्र अग्रे पश्यामः, तत्र एकनिमेषः,
अस्तु तर्हि अग्रे सः वदति अग्रिमश्लोकः अस्ति तत्र विधिना मन्त्रयुक्तेन रुक्षापि मथितापि च प्रयच्छति फलं भूरि रमणि भूरि भूमिररणीव हुताशनम् इति द्वितीयः श्लोकः। विधिना मन्त्रयुक्तेन रूक्षापि मथितापि च प्रयच्छति फलं भूमिः अरणीव हुताशनम् इति तत्र प्रतिपादयति। सः वदति कथमस्ति विधिना मन्त्रयुक्तेन मन्त्रप्रयोगसहितेन विधिना मथितः भवति चेत् किं भवति तत्र अरणि इव भूमिः उदाशनं यदा हरणि यदा उदाशनं प्रयच्छति तद्वत् भूमि फलं ददाति इत्यर्थः। इत्युक्ते यदा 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 वयं जानीमः यज्ञादिसन्दर्भेषु तत्र किं भवति अरणि इति भवति। तद् नाम शुष्कं काष्ठमस्ति। तस्य मथनेन ततः अग्निः भवति। ततः अग्निः उत्पन्ना भवति। तत्र शुष्ककाष्ठाद् अग्निः उत्पन्ना भवति। तर्हि तस् कथं भवति इति तदेव तत्र वदति मन्त्रप्रयोगसहितेन विधिना मथितः भवति चेत् शुष्कः अपि मन्थनकाष्ठः अग्निं ददाति। एवमेव सुमन्त्रितेन तत्र किमस्ति विधिना मन्त्रयुक्तेन रूक्षापि मथितापि च अरणीव हुताशनं ददाति। एवं भूमिः फलं प्रयच्छति इति शनैः शनैः आक्रान्ता चेत् कठोरा अपि भूमिः फलं ददाति इत्यर्थः। भूमिरपि तत्र फलं ददाति इति आशयः। तर्हि तावदुक्त्वा सः अग्रे गच्छति। तत्र किमस्ति तत्र पुनः वदति तस्य इतोपि अस्ति श्लोकः प्रजानां पालनं शस्यं स्वर्गकोशस्य वर्धनं पीडनं धर्मनाशाय पापाय यशसे स्थितम् इति अस्ति। प्रजानां पालनं शस्यं स्वर्गकोशस्य वर्धनं पीडनं धर्मनाशाय पापाय अयशसे स्थितम् इति अस्ति। इत्युक्ते तत्र प्रजानां पालनं सः भासुरकः मृगेन्द्रः तर्हि तं वदति तं बोधयति प्रजानां पालनं शस्यं स्तुत्यमस्ति। शस्यं नाम स्तुत्यं स्वर्गकोशस्य वर्धनमस्ति तद् अर्थात् स्वर्गकोशस्य स्वर्गरूपस्य कोशस्य किमस्ति वर्धनमस्ति तद् अर्थात् तत्र वर्धते। पीडनं धर्मनाशाय अनन्तरं पीडनं क्रियते चेत् किं भवति धर्मनाशः भवति। पीडनं धर्मनाशाय पापाय अशसे स्थितं तेन किं भवति धर्मनाशः भवति पापाय भवति पापं च आचरितं भवति तेन अयशः भवति अर्थात् किं भवति अपकीर्तिः अपि जायते इति वदति। प्रजानां पालनं शस्यं स्वर्गकोशस्य वर्धनं पीडनं धर्मनाशाय पापाय यशसे स्थितम् इति। तदनन्तरम् अग्रे वदति गोपालेन प्रजाधेनोर्वित्तदुग्धं शनैः शनैः पालनात् पोक्षणात् ग्राह्यं न्याय्यां वृत्तिं समाचरेत् इति अस्ति। न्याय्यां वृत्तिं समाचरेत् एतत् सर्वं महत्वपूर्णमस्ति। गोपालेन प्रजाधेनो वित्तदुग्धं शनैः शनैः पालनात् पोषणात् ग्राह्यं न्याय्यां वृत्तिं समाचरेत्। यदा गोपालकः भवति गोपालकः धेनोः रक्षणं करोति। गोपालकः किं करोति धेनुं प्रीत्या पालयति। गोपालः अत्यंत प्रीत्या धेनुं पालयति। तेन किं प्राप्नोति पालयति सः पोषयति। पालनं पोषणम् इत्यादिकं पालनात् पोषणात् किं भवति सः शनैः शनैः दुग्धं संगृह्णाति। तस्य पालनेन अन्ये कृपया आली पाहिजे बा बोलवायला तर काही नाही
भिन्नता मधुकरः भवान् कृपया बोधयतु। मम ध्वनिः श्रूयते? हरि ओम्। आम् महोदय। अस्तु मधुकर भवान् किञ्चित् पश्यतु। अस्तु तत्र गोपालेन यथा धेनोः किं भवति पालनं पोषणं करोति शनैः शनैः दुग्धं प्राप्नोति एवमेव दुग्धं एवं राजा अपि गोपालः कारण गो इति भूमि इत्यर्थः अपि अस्ति राजा अपि गोपालः तेन किं करणीयं भवति प्रजारूपी धेनोः अर्थात् प्रजा इति धेनु इति प्रजारूपी धेनोः किं प्रजारूपायाः धेनोः पालनं पोषणं च कृत्वा शनैः शनैः ततः वित्तरूपस्य दुग्धस्य संग्रहणं कुर्यात् इति तदेव प्रजाधेनोः वित्तदुग्धम् इति प्रजारूपायाः धेनोः वित्तरूपं दुग्धं शनैः शनैः स्वीकुर्यात् इति अस्ति तदेव कालनात् प्रोषणात् न्यायावृत्तिं समाचरेत् इति तत्र सः न्यायपूर्णं व्यवहारं कुर्यात् इति अस्ति यदा जनानां हस्ते धनम् अस्ति इति कृत्वा राज्ञा तत् सर्वं सङ्गृहीतव्यं नास्ति तथा न शक्यते तदर्थं तथा कर्तुं योग्यं नास्ति तत् न्यायपूर्णव्यवहारः नास्ति इत्यर्थः किमर्थं तदा वदति अन्यथा विपरीतं चेत् कथं भवति इति वदति पश्यतु अजामिव प्रजां मोहात् यो हन्यात् पृथिवीपतिः तस्यैका जायते तृप्ति न द्वितीया कथंचन इति वदति अजामिव यदा अजानां हिंसा भवति हत्या भवति मरणं भवति यदि राजा मोहात् अजाम् इव प्रजां मारयेत् अजाः इव प्रजां मारयेत् तस्य राज्ञः तु किं भवति किं तस्य एका तृप्तिः पूर्णा भवति अर्थात् मारणस्य पूर्णता भवति तृप्तिः भवति परन्तु द्वितीया तृप्तिः तु कुत्रापि अन्यत् किमपि न भवति हिंसाजनिता काचित् तृप्तिः तु जायेत एव कस्यचित् मारणेन कश्चन आनन्दः भवति तत्तु भवत्येव परन्तु अन्यविधा कापि तृप्तिः न जायते अन्यविधा कापि तृप्तिः तस्य न जायते इत्यर्थः इति तस्य केवलम् अपरस्य मारणेन यः आनन्दः भवति सः आनन्दः तु भवत्येव परन्तु तद्विहाय अन्यत् किमपि न भवति तदेव अजामिव प्रजां मोहात् यदा प्रजाम् अजामिव यदि मारयति यदि हन्यात् पृथ्वीपतिः तस्य एका तृप्तिः जायते परन्तु द्वितीया न कथंचन द्वितीया तृप्तिः तद् विहाय अन्य कापि तृप्तिः न भवेत् इति तस्मात् किं करणीयं तत्र इतोपि तत्र एवमस्ति फलार्थी नृपतिर्लोकान् पालयेत् यत्नमास्थितः दानमानादितो येन मालाकारोऽङ्कुरानिव इति अस्ति कथं फलार्थी नृपतिर्लोकान् पालयेत् यत्नमास्थितः दानमानादितो येन मालाकारोऽङ्कुरानिव तत्र वदति मालाकारः भवति यः माला निर्माणं करोति मालाकारः यथा मालाकारः अङ्कुरान् यदा तत्र तस्य सस्यानाम् अङ्कुरान् किं करोति जलदानेन किं करोति सः जलदानेन तत् प्रयत्नेन सः पालयति एवमेव किमस्ति नृपतिः किं करणीयं फलार्थी नृपतिः अर्थात् यः नृपतिः फलम् अपेक्षमाणः अस्ति तेन राजा अपेक्षमाणः राजा अपि किं करणीयं दानमानादितो येन अर्थात् जनानां कृते दानं देयं भवति जनानां सन्माननं करणीयं भवति तादृश दानमानादितो येन दानमानादिरूपेण जलेन
तेषां किं करणीयं जलस्य दानेन प्रयत्नेन ताः प्रजाः परिपालयेत् इति। अर्थात् नृपतिः फलार्थी नृपतिः यत्नम् आस्थितः लोकान् पालयेत्। कथं? दानमानादितोयेन। अर्थात् कदाचित् जनानां कृते किमपि दानं देयं, कदाचित् तत्र एतत् किं सम्मानादिकं करणीयं, तादृशतोयेन यदा मालाकारः जलप्रदानेन अङ्कुराणां वर्धनं करोति तादृशम् एतत् करणीयं भवति इत्याशयः तस्य। तर्हि तदुक्त्वा अग्रे गच्छामः वयं। तत्र एवम् उक्तमस्ति, पश्यतु, फलार्थी नृपतिर्लोकान् लोकान् पालयेद्यत्नमास्थितः दानमानादितो येन मालाकारोऽङ्कुरानिव इति उक्त्वा अग्रे वदति। अग्रे पुनः एषा चर्चा अग्रे चलति। एतदेव विवरणं पुनः एतस्मिन् विषये अग्रे अग्रे विवरणमस्ति। तत्र इतोपि एकं द्वयं श्लोकं पश्यामः। किञ्चित् दीर्घमस्ति, अत्र श्लोकाः बहवः सन्ति, परन्तु द्वित्रि तत् सामान्यं तस्मिन्नेव विषये प्रतिपाद्यमस्ति। इतोपि एकं द्वयं पश्यामः। यथा एतं श्लोकं पश्यामः वयम् इदानीम्। एतं श्लोकं पश्यामः। यथा गौर्दुह्यते काले पाल्यते च तथा प्रजा सिच्यते चीयते चैव लता पुष्पफलप्रदा इति अस्ति। अर्थात् यथा गौर्दुह्यते काले पाल्यते च तथा प्रजा सिच्यते चीयते चैव लता पुष्पफलप्रदा। तत्र एवमस्ति, तत्र यथा काचित् गौः सम्यक् पाल्यते, तस्य रक्षणं सम्यक् भवति, पालनं सम्यक् भवति, किं भवति? यथा एवं येन प्रकारेण गौः सम्यक् पाल्यते तर्हि किं भवति? काले दुह्यते, काले सा दोहनं करोति, दुह्यं प्राप्नोति, दुह्यते। तदनन्तरं किमस्ति? यथा काचित् लता, एवमेवमस्ति, काचित् लता यदि एवमस्ति जलेन सिच्यते, समयानुसारं यदा जलेन सेचनादिकं करोति तर्हि तत्र किं भवति? ततः फलं पुष्पं वा चीयते, प्राप्नोति इत्यर्थः। एवमेव प्रजाः अपि सम्यक् पालिताः चेत् ततः अपि किं प्राप्तुं शक्नोति? प्रजानां हस्तादपि किमपि प्राप्तुं, प्रजाः किं यच्छन्ति? प्रजाः करादिकं यच्छन्ति। यदि जनानां सम्यक् जीवनं भवति ते करादिकं यच्छन्ति। यदि जनानां जीवनं सम्यक् नास्ति ते करादिकं दातुं न शक्नुवन्ति। यदा वयं जानीमः, यदा इदानीं महामारी इति चलति तर्हि जनानां यत्किमपि पूरणीयमस्ति सर्वत्र गत्वा जनाः अवकाशं पृच्छन्ति, अस्माकं हस्ते धनं नास्ति, अग्रे ददामः। किमर्थं? धनं नास्ति। तर्हि एवम् अग्रे दद्मः इति किमर्थं भवति? यदा कष्टं भवति चेत्। यदि प्रजाः सम्यक् परिपाल्यन्ते तर्हि तेषां हस्ते धनं भवति, ते सर्वदा स्वयमेव आगत्य करादिकं यच्छन्ति। तदेव वदति, यथा गौः दुह्यते काले पाल्यते च तथा प्रजाः अपि तादृशाः। ते किं? सिच्यते चीयते चैव लता पुष्पफलप्रदा भवति। लता अपि एवमस्ति, सम्यक् काले जलसेचनादिकं करोति चेत् तदपि पुष्पाणि चीयते। एवं यथा बीजाङ्कुरः सूक्ष्म प्रयत्नेन अभिरक्षितः फलप्रदो भवेत् काले तद्वद्लोकः सुरक्षितः। पश्यतु, एकं बीजं स्थापयामः वयं। यदा बीजाङ्कुरः, तस्मात् बीजात् एकः लघु अङ्कुरः जातः। यदा बीजाङ्कुरः सूक्ष्मः प्रयत्नेन अभिरक्षितः, अर्थात् श्रमेण वयं किं कुर्मः? तस्य रक्षितः भवति सः अङ्कुरः चेत् कालान्तरे सः फलं ददाति। तत्र संशयः एव नास्ति। तत्र यथा बीजाङ्कुरः सूक्ष्मः भवति, अङ्कुरः बहु सूक्ष्मः भवति, सः सूक्ष्मः अपि अङ्कुरः किं भवति? प्रयत्नेन रक्षितः भवति चेत् कालान्तरे सः फलं ददाति। एवमेव किं भवति? फलप्रदो भवेत् काले तद्वद् लोकः सुरक्षितः। यदि लोकः सुरक्षितः भवति, लोकः यदि सुरक्षितः भवति चेत्, सम्यक् रक्षितः भवति चेत् कालान्तरे फलप्रदः भवति इति। अर्थात्
सम्यक् प्रजापरिपालनं कार्यम् इति वस्तुतः एतेषां सर्वेषां श्लोकानाम् आशयः। राज्ञा सम्यक् परिपालनं करणीयं, प्रजानाम् उपभोगः न करणीयः इति एतेषां श्लोकानाम् आशयः। यदा प्रजाः सन्ति ते दुर्बलाः सन्ति इति कृत्वा अधिकारिभिः सर्वदा तेषाम् उपरि महान् सम्मर्दः न करणीयः इति श्लोकानां सारांशः। इतोपि श्लोकद्वयम् अस्ति, तदपि दृष्ट्वा वयम् अग्रे गच्छामः। हिरण्यधान्यरत्नानि यानानि विविधानि च तथान्यदपि यत्किञ्चित् प्रजाभ्यः स्यान्महीपतेः। पश्यतु, एवमस्ति, हिरण्यधान्यरत्नानि यानानि विविधानि च तथा अन्यदपि यत्किञ्चित् प्रजाभ्यः स्यात् महीपतेः। सुवर्णं, धान्यं, रत्नं, विविधानि वाहनानि च किं भवति? तदा अन्यत् यत्किञ्चिदपि उपभोगसाधनं राज्ञा प्रजानां सकाशात् एव प्राप्यते। यदा राजा यत्किमपि अनुभवति, सुवर्णं वा भवतु, रत्नानि वा भवतु, अन्यत् किमपि वाहनानि वा भवतु, यत्किमपि वा भवतु, यत्किमपि राज्ञः समीपमस्ति तत्सर्वं कुतः प्राप्नोति? तत्सर्वं प्रजाभ्यः प्राप्नोति। राजा राज्ञे आकाशात् किमपि न पतति, सर्वं जनेभ्यः प्राप्नुवन्ति सर्वाणि वस्तूनि। तर्हि तद् अवगन्तव्यम् इत्यर्थः। राज्ञा तत् सर्वम् अवगन्तव्यम्। वस्तुतः यस्य बलं भवति, अधिकारः भवति, तद् विस्मरति सः। किं भवति? सः तत्सर्वं विस्मरति। एतत् सर्वं कुतः आयाति इति विस्मरति। वस्तुतः एतत् सर्वं कुतः आयाति? प्रजाभ्यः। तस्मात् लोकानुग्रहकर्तारः प्रवर्धन्ते नरेश्वराः। राजानः प्रवर्धन्ते, कीदृशराजानः प्रवर्धन्ते? लोकानुग्रहकर्तारः। कीदृशाः? लोकानुग्रहकर्तारः। ये प्रजानाम् अनुग्रहं कुर्वन्ति, ये प्रजानाम् अनुग्रहं कुर्वन्ति ते राजानः प्रवर्धन्ते, ते राजानः अग्रे गच्छन्ति। लोकानुग्रहकर्तारः प्रवर्धन्ते नरेश्वराः। लोकानां संक्षयाच्चैव क्षयं यान्ति न संशयः। विपरीतं किं भवति? यदि प्रजानां क्षयः भवति, प्रजानां वर्धनं प्रगतिः नास्ति, क्षयः भवति, तर्हि किं भवति? तत्र संशयाच्चैव क्षयं यान्ति न संशयः। तत्र क्षयं तु यान्ति एव, तत्र संशयलेशोऽपि न। राज्ञः क्षयः तु निश्चितमेव अस्ति इति एते सर्वे जन्तवः मिलित्वा भासुरकस्य पुरतः एवं तत्र सर्वमेतत् प्रतिपादितम्। तर्हि इदानीम् अग्रे वयं पश्यामः। अथ तेषां तद्वचनम् आकर्ण्य भासुरकः अह। एतत् सर्वं श्रुत्वा भासुरको नाम सिंहः, तस्य पुरतः एव एतेषां तत्र सर्वं विवरणं प्रवृत्तम्। इदानीम् एतत् सर्वं यदा उक्त्वा भासुरकस्य पुरतः यदा सर्वे तेषां तद्वचनम् आकर्ण्य भासुरकः आह। किमाह भासुरकः? अहो सत्यमभिहितं भवद्भिः। भासुरकस्य आनन्दः इदानीं। किमर्थं? सः इदानीं श्रमं विना तस्य समीपं सर्वे मृगाः समयधर्मानुसारं टाइम टेबल स्थापितमस्ति। टाइम टेबल अनुसारम् एकैक मृगः, एकैक जन्तुः प्रतिदिनम् आगच्छति भोजनार्थं। तर्हि तस्य का समस्या अस्ति? इदानीं सः वदति, अरे अरे भवता तु सम्यक् एव उक्तम्, इदानीं सत्यम् अभिहितं भवद्भिः। परं यदि तत्र मम उपविष्टस्य अत्र नित्यमेव एकैकः तत्र मृगः समागमिष्यति, तन्नूनं सर्वानपि भक्षयिष्यामि इति उक्तवान् सः। सः किं वदति? यदि मम पुरतः, यदा भवतां कथनानुसारं मम उपविष्टस्य मम पुरतः नित्यमेव न एकैकः मृगः समागमिष्यति, यदि एकैकः मृगः प्रतिदिनं न समागमिष्यति, तन्नूनं
सर्वानपि अहं भक्षयिष्यामि इति, सर्वानपि अहं भक्षयिष्यामि इति वदति। सः भीषयति इदानीम्। अथ अथ किमुक्तं तदाग्रे तत्र एवं अथ ते तथैव प्रतिज्ञाय कुत्र अस्ति अत्रैव अथ ते तथेति प्रतिज्ञाय तत्र निर्वृतिभाजः तत्रैव वने निर्भयाः ते पर्यटन्ति। इदानीं तयोः मध्ये इदानीं समयधर्मः निश्चितः। तदाधारेण तदा यदा एते सर्वे मृगाः ततः निर्गताः तदैव प्रतिज्ञाय निर्वृतिभाजः अर्थात् ते निर्वृतिभाजः जाताः, निश्चिन्ताः जाताः। तदनन्तरं तथैव अस्तु इति वचनं दत्त्वा ततः प्रतिज्ञाय वचनं दत्त्वा निश्चिन्ताः। तदेव निर्वृतिभाजः इत्युक्ते निश्चिन्ताः सन्तः भयं विना वने सर्वत्र विचरन्ति। अर्थात् इदानीं चिन्ता नास्ति। बासुरकः इदानीं कस्यापि हननं न करोति, यः गच्छति तस्यैव हननं करोति इति निर्णयः जातः। अस्तु नाम तर्हि अग्रे एकस्य प्रतिदिनं क्रमेण याति। प्रतिदिनम् एकः जन्तुः, एकः कश्चन पशुः एवं प्रतिदिनं तस्य समीपं गच्छति। वृद्धो वा कः गच्छति? कश्चन वृद्धः गच्छति। इदानीं तस्य जीवने अधिकलाभः नास्ति, तादृश कश्चन वृद्धः वा अथवा वैराग्ययुक्तः वा। कश्चन पशुः वैराग्ययुक्तः, तस्य वैराग्यः भवति लौकिकजीवने, तर्हि तादृशः कश्चन शोकग्रस्तो वा, कश्चन शोकेन दुःखेन गच्छति, अथवा कश्चन एवमस्ति गृहस्वामी, तस्य पुत्रकळत्राणां नाशः न भवेत् इति कृत्वा स्वयं बलिरूपेण गच्छति। एवमेव भिन्न भिन्न विचारेण वृद्धः वा, वैराग्यमुक्तः वा, शोकग्रस्तः वा, पुत्रकळत्रनाशभीतः वा, तेषां मध्यात् तस्य समीपं भोजनार्थं मध्याह्नसमये उपतिष्ठते। यदा प्रतिदिनं मध्याह्नसमये तत्र भोजनसमये भोजनकाले एतेषु कश्चन एकः तत्र प्रतिदिनं तत्र गच्छति, एवं तत्र भोजनार्थम् उपतिष्ठते, तस्य समीपं गत्वा तिष्ठति। कस्य? भासुरकस्य समीपम्। इदानीं कथायाः अग्रिमः भागः। अथ कदाचित् जातिक्रमात् शशकस्य अवसरः समायातः। कश्चन लघु शशकस्य इदानीम् अवसरः आगतः। तस्य भासुरकस्य भोजनार्थं तेन गन्तव्यम्। इदानीं कदाचित् जातिक्रमात् च तत्र कश्चन जातिः भवति। प्रथमं हरिणः स्यात् अथवा महिषः स्यात्, एकः वानरः स्यात् अथवा कोऽपि अन्यः स्यात्, भल्लूकः स्यात्। इदानीम् एवं रोटेशन् अनुसारं शशकस्य दिवसः आगतः। शशकेन गन्तव्यम् आहाररूपेण। अथ कदाचित् जातिक्रमात् शशकस्य अवसरः समायातः। सः समस्तमृगैः प्रेरितः अनिच्छन्नपि मन्दं मन्दं गत्वा तस्य वधोपायं चिन्तयन् वेलातिक्रमं कृत्वा व्याकुलितहृदयः यावद् गच्छति तावद् मार्गे कूपमेकं दृष्टवान्। एवमस्ति, सः समस्तमृगैः प्रेरितः। इदानीं किमस्ति? तस्य समयः आगतः। तर्हि सर्वे उक्तवन्तः भवता गन्तव्यम् इदानीं। तर्हि किमपि तत्र उपायान्तरं नास्ति, एग्रीमेण्ट् अस्ति। तर्हि तदनुसारं समस्तमृगैः प्रेरितः, इच्छन्नपि, तस्य इच्छा नास्ति, तथापि मन्दं मन्दं गत्वा मार्गे सः तस्य वधोपायं चिन्तयन्, तस्य सिंहस्य वधोपायं चिन्तयन्, कथम् एतस्य हननं कर्तुं शक्यते इति वधोपायं चिन्तयन् वेलातिक्रमं कृत्वा, अर्थात् निश्चितसमये न प्राप्तवान्, वेलातिक्रमः जातः, समयस्य अतिक्रमः जातः, अर्थात् अग्रे गतः। अतिक्रमं कृत्वा व्याकुलितहृदयः, अरे अत्यन्तं दुःखेन क्षुभितहृदयः सः, व्याकुलितहृदयः यावद् गच्छति, एवं तस्य सिंहस्य समीपं प्रति यदा गच्छति तावन् मार्गे कूपमेकं दृष्टवान्। तत्र मार्गे कश्चन कूपः दृष्टः। यावत् कूपोपरि याति, तदा कूपस्य एवं पार्श्वेन यदा गच्छति सः, यावद् कूपोपरि गच्छति सः एवं क्षुभितहृदयः भूत्वा तत्र कूपस्य समीपे गमनसमये तत्र किं जातम् इत्युक्ते आत्मनः प्रतिबिम्बं ददर्श। कूपमध्ये, कूपस्य मध्ये, कूपमध्ये
आत्मनः प्रतिबिम्बं ददर्श। स्वस्य प्रतिबिम्बं सः तत्र दृष्टवान्। दृष्ट्वा च तेन हृदये चिन्तितं यत् भव्य उपायो अस्ति। तद्दृष्ट्वा सः किं चिन्तितवान्? इदानीं मनसि चिन्तितवान्, इदानीं कश्चन उत्तमः उपायः प्राप्तः, इदानीं भव्यः उपायः अस्ति इति। अहं भासुरकं प्रकोप्य स्वबुद्ध्या अस्मिन् कूपे पातयिष्यामि इति। अर्थात् सः किं चिन्तयति? अहं भासुरकं कथञ्चित् प्रकोप्य, कोपं कृत्वा, कोपं कारयित्वा, कोपं जनयित्वा किं करिष्यामि? अहं स्वबुद्ध्या अस्मिन् कूपे पातयिष्यामि भासुरकम् इति सः मनसि निश्चितवान्। अथ असौ दिनशेषे भासुरकसमीपं प्राप्तः। विलम्बेन मध्याह्ने गन्तव्यमस्ति, परन्तु एषः प्राप्तवान् कदा? सायङ्काले। अथ असौ दिनशेषे, दिनशेषे इत्युक्ते तत्र बहु सायङ्काले दिनशेषे भासुरकस्य समीपं प्राप्तवान्। शशकः सन्ध्याकालः जातः, सन्ध्यासमये सः भासुरकस्य समीपं प्राप्तवान्। तर्हि सः समस्तमृगैः, क्षम्यतां, सिंहोऽपि वेलातिक्रमेण किं भवति? क्षुक्षामकण्ठः कोपाविष्टः सृक्कणी परिलेलिहन् अचिन्तयत्। सृक्कणी परिलेलिहन् अचिन्तयत्। सृक्कणी इति तत्र सृक्कणी इत्युक्ते दन्तानाम् अन्तर्भागः, सः भागः अस्ति। किमस्ति? ओष्ठप्रान्तभागः इति अस्ति सृक्कणी इति। सृक्कणी इति ओष्ठस्य यदा वयम् एवं जन्तवः, सिंहः इत्यादिकं तेषां जिह्वया अन्तः एवं चालयन्ति खलु, तर्हि तादृशं परिलीलिहन् इति। एवं परिलेहनं कृत्वा किं करोति स्म सः? सिंहोऽपि वेलातिक्रमेण क्षामकण्ठः, तर्हि तस्य महती बुभुक्षा, क्षामकण्ठः, पुनः कोपः अपि अस्ति, कोऽपि आगतः इति, कोपाविष्टः सृक्कणी परिलेलिहन्। तत्र सृक्कणी परिलेलिहनं लिह्यति इति जिह्वया यद् लेपनं करोति तदा एवम् अन्तः कृत्वा सः किं करोति? विचिन्तयति, अहो प्रातराहाराय निस्सत्वं वनं मया कर्तव्यम्। इदानीं किं करणीयं भवति? प्रातः अहम् एवं करोमि, अहम् अस्मिन् वने स्थितान् सर्वान् अपि मृगान् अहं किं करिष्यामि? खादामि। इदानीम् एकमपि अहं न त्यजामि, सर्वान् अपि मृगान् अहं इदानीं करिष्यामि। प्रातःकालीन आहाराय श्वः सर्वान् अहं मारयिष्यामि इति वदति। कारणं तस्य महान् कोपः अपि अभवत्। सः वदति पुनः, एवं सः चिन्तयतः तस्य शशकः मन्दं मन्दं गत्वा प्रणम्य तस्य अग्रे स्थितः। महान् कोपः तस्य, बुभुक्षा अपि अस्ति। तन्मध्ये एक लघु शशः आगतः, तस्य किमपि नास्ति तद्। यदा महाबुभुक्षा भवति तत्र तस्मिन् समये केवलम् एक द्राक्षाफलं प्राप्तम् इव अस्ति तद् तस्य पुरतः एव एक शशकः। तर्हि तस्य कोपः, विलम्बस्य कोपः, बुभुक्षा, एतत् सर्वम् एकदा। तस्य पुरतः गत्वा चिन्तयतः तस्य शशकः मन्दं मन्दं गत्वा प्रणम्य तस्य अग्रे स्थितः, प्रणामं कृत्वा स्थितः। अथ तं प्रज्वलितात्मा, अरे सः तु बहु उष्णः जातः, प्रज्वलितात्मा इति वदति। प्रज्वलितात्मा भासुरकः भर्त्सयन् आह। तत्र यदा अतिकुपितान्तरङ्गः, प्रज्वलितात्मा इत्युक्ते अतिकुपितान्तरङ्गः, तस्य एवमस्ति। भासुरकः भर्त्सयन् आह, तस्य तर्जनं कृतवान्, सम्यक् तर्जनं कृत्वा वदति, रे शशकाधमा, एकतः तावत् त्वं लघु, भवान् किम्? अत्यन्तं लघु अस्ति भवान्, एतावत् मांसः अस्ति भवते। तदेव रे शशकाधमा, एकतः तावत् त्वं लघु प्राप्तः, अपरतः वेलातिक्रमेण, तदपि कदा अस्ति? महान् विलम्बः जातः इदानीं, महता विलम्बेन भवान् इदानीं प्राप्तः। तदस्मात् अपराधात् त्वां निपात्य प्रातः सकलान्यपि मृगकुलानि उच्छेदयिष्यामि इति वदति सः। अहं किं करिष्यामि? इदानीं भवन्तं, तस्मात् अपराधात् भवन्तं त्वां निपात्य, तव मरणं तु निश्चितं, कारण सः मरणाय एव आगतवान्। तेन न किं करिष्यामि? अहं प्रातः
सकलान्यपि मृगकुलानि उच्छेदयिष्यामि। प्रातः काले तु अहं सर्वेषामपि जन्तूनां हननं करिष्यामि। इदं केवलम् अद्य भवतः हननेन भवतः मारणेन एतत् समाप्तं न भवति इति वदति। तर्हि सः वदति, सः किं वदति शशकः, शशकस्य वाक्यं पश्यतु। अतः शशकः तत्र एवमस्ति, पश्यतु। एवं चिन्तयतः तस्य शशकः मन्दं मन्दं गत्वा प्रणम्य अग्रे स्थितः। अथ तं प्रज्वलितात्मा भासुरकः भर्त्सयन् आह, रे शशकाधम, एकतः तावत् त्वं लघु प्राप्तः, अपरतः वेदातिक्रमेण तदस्मात् अपराधात् त्वं निपात्य प्रातः सकलान्यपि मृगकुलानि उच्छेदयिष्यामि इति वदति सः। अथ शशकः किं चिन्तयति? अथ शशकः सविनयं प्रोवाच, स्वामी न अपराधो मम न च अन्यमृगाणां तच्छ्रूयतां कारणं। सः वदति, भवान् क्षम्यताम्, एषः मम अपराधः नास्ति, अन्यमृगाणामपि तत्र अपराधः नास्ति, तच्छ्रूयतां कारणम् इति। तस्य किमपि कारणमस्ति, तत् कारणं भवान् शृणोतु इति वदति। सिंह आह, सत्वरं निवेदय, शीघ्रं कथयतु भवान्, यावन् मम दंष्ट्रान्तर्गतो न भवान् भविष्यति इति। अरे मम दंष्ट्रान्तर्गतः न भवति तावत् अभ्यन्तरे भवान् शीघ्रं वदतु, इदानीं भवते अधिकसमयः नास्ति, सत्वरमेव भवान् मम दंष्ट्रान्तर्गतः भविष्यति, शीघ्रमेव कथय इति वदति। शशकः आह, स्वामी समस्तमृगैः अद्य जातिक्रमेण मम लघुतरस्य प्रस्तावं विज्ञाय ततः अहं 5 शशकैः समं प्रेषितः। तत्र किं जातं? जातिक्रमेण मम लघुतरस्य अद्य नियमः जातः। समस्तमृगैः किं कृतम्? अद्य जातिक्रमेण मम लघुतरस्य प्रस्तावं विज्ञाय अहं किं चिन्तितवान्, अरे भवान् तु यदावत् महान् अस्ति, अल्पेन मया भवतः बुभुक्षा तु निवारिता न भवति, तर्हि अहं किं कृतवान्, मम लघुतरस्य प्रस्तावं विज्ञाय तदा अहं 5 शशकैः समं प्रेषितः इति। अन्ये सर्वे मिलित्वा 5 शशकैः सह अहं प्रेषितः, अर्थात् मया सह इतोपि 5 अन्ये शशकाः अपि आसन्, वयं 6 इति वयं निर्गताः, समं प्रेषितः। ततश्च अहम् आगच्छन् अन्तराळे महता केनचित् अपरेण सिंहेन क्षितिविवरात् निर्गत्य अभिहितः। अर्थात् तत्र मार्गे किं जातम्, आगमनकाले तस्मिन् अन्तराळे महता केनचित् अपरेण सिंहेन, अरे मार्गे अपरः कश्चन महान् सिंहः, सः किं कृतवान्, क्षितिविवरात्, तत्र क्षितौ एक विवरमासीत्, भूमौ कश्चन गर्तः, तत्र गर्तः आसीत्, अस्मात् गुहात्, गुहा इति क्षितिविवरात् इति गुहा, गुहात् निर्गत्य अपिहितः। रे क्व प्रस्थिता यूयम्, ए भवन्तः सर्वे कुत्र गच्छन्ति? अभीष्टदेवतां स्मरता, अरे इदानीं भवतां मरणकालः जातः, अभीष्टदेवतायाः स्मरणं कुर्वन्तु इति सः सिंहः अस्मान् उक्तवान्। ततो मया अभिहितं, किम् अहं किम् उक्तवान्, तत्र सः वदति, अहम् उक्तवान् किमस्ति, वयं स्वामिनः भासुरकसिंहस्य, वयं इदानीं भासुरकसिंहस्य सकाशम् आहारार्थं समयधर्मेण गच्छामः इति अस्ति। अस्माकमेवमस्ति, वयं किमर्थं गच्छामः, अस्माकमेवमस्ति, भासुरको नाम सिंहः अस्ति, तस्य सकाशम् आहारार्थं समयधर्मेण गच्छामः, समयधर्मेण इति टैम् टेबल् अनुसारम् अस्माकं गमनमस्ति इदानीं तत्र इति। ततः तेन अभिहितं, तत् श्रुत्वा सः किम् उक्तवान्, ततः तेन अभिहितं, यद्येवं तर्हि मदीयमेतद्वनं मया सह समयधर्मेण समस्तैरपि श्वापदैः वर्तितव्यम् इति वदति। श्वापदैः इति जन्तुभिः। सः वदति, किं वदति, तर्हि एतद् मदीयं वनमिति सः उक्तवान्। अर्थात् सः सिंहः, अपरः सिंहः किम् उक्तवान् इति, एतत् मदीयं वनं, मया सह समयधर्मेण समस्तैरपि श्वापदैः वर्तितव्यम्
इति सर्वैः श्वापदैः जन्तुभिः वर्तितव्यम्। चौररूपी सः भासुरकः। सः कश्चन चोरः अस्ति। सः भासुरकः नाम सिंहः चोरः अस्ति, चोररूपी अस्ति सः। सः अत्र तत्र तदनन्तरं किम्? अथ इदानीं किमस्ति? यदि सः अत्र राजा ततो विश्वासस्थाने चतुरः शशकान् अत्र धृत्वा तम् आहूय द्रुततरम् आगच्छ इति वदति। अथ यदि सः अत्र राजा, कः? भासुरकः। यदि राजा अस्ति तर्हि किं करोतु? ततः विश्वासस्थाने चतुरः शशकान् अत्र धृत्वा तम् आहूय द्रुततरम् आगच्छ। भवान् एवं करोतु। तत्र पञ्च आहत्य पञ्च शशकाः, ततः चतुरः तत्र शशकान् अत्र स्थापयतु, अनन्तरं भवान् गत्वा तम् आनयतु द्रुततरम् इति। येन यः कश्चित् आवयोः मध्यात् पराक्रमे येन यः कश्चित् आवयोः मध्यात् पराक्रमेण राजा भविष्यति सः सर्वान् एतान् भक्षयिष्यति इति। सः किं वदति? पूर्णम् असत्यं वदति। चटुलः सः वदति किमुक्तं? यः कश्चित् आवयोः मध्यात् पराक्रमेण राजा भविष्यति तम् आह्वयतु भवतः भासुरकः नाम सिंहम्। आवयोः मध्ये स्पर्धा भवति, युद्धं भवति, ततः यः राजा भविष्यति सः सर्वान् एतान् भक्षयिष्यति इति। ततोऽहं तेन आदिष्टः स्वामि सकाशम् अभ्यागतः। इदानीं ततः अहं तेन आदिष्टः स्वामि सकाशम् अभ्यागतः। तस्य आदेशानुसारम् इदानीम् अहं भवतः पुरतः उपस्थितः इति। एतद्वेला व्यतिक्रम कारणम्, एतदेव वस्तुतः मम विलम्बस्य कारणम् अत्र प्राप्तं। तदत्र स्वामी प्रमाणम्, भवानेव तत्र प्रमाणम् इदानीम् इति एतावत् विनयेन सः शशकः सिंहस्य पुरतः उपस्थापितवान्। तच्छ्रुत्वा भासुरकः भद्र यद्येवं तत् सत्वरं दर्शय मे तं चौरसिंहम्। अरे तं चौरसिंहं सत्वरं मां दर्शय। सः कुत्र अस्ति? दर्शय मे तं चौरसिंहं येनाहं मृगकोपं तस्य उपरि क्षिप्त्वा स्वस्थः भवामि। इदानीं मम सर्वेषां मृगाणाम् उपरि जन्तूनाम् उपरि कोपः अस्ति। इदानीम् अहं किं करिष्यामि? येनाहं मम मृगकोपं तस्य उपरि क्षिप्त्वा, कस्य उपरि? अपरस्य सिंहस्य उपरि स्वस्थ कृत्वा अहं स्वस्थः भवामि इति सः कथयति। उक्तं च भूमिर्मित्रं हिरण्यं च विग्रहस्य फलत्रयं नास्त्येकमपि यद्येषां न तं कुर्यात् कथंचन। तत्र इदानीं राजधर्मं प्रतिपादयति। तत्र एतद् राजा सः अपरः एषः भासुरकः, भासुरकस्य मुखेन वस्तुतः राजधर्मं प्रतिपादयति अत्र। तदस्माभिः अत्र वस्तुतः बालकानां कृते कथा इति नास्ति एषा। एषा तु राजधर्मं प्रतिपादयितुं कथा अस्ति। तर्हि एतेन एकं राजधर्मं तत्र वदति। पश्यतु, भूमिः मित्रं हिरण्यं च विग्रहस्य फलत्रयं। युद्धस्य मिनिमम् एतेषु किमपि एकं फलं भवेत्। किं? तत्र एकं तु किं भवितुमर्हति? भूमिः, अन्यथा मित्रम्, अन्यथा किं भवितुमर्हति? तत्र धनम् अथवा मित्रं प्राप्येत। यदि एतेषु एकमपि न प्राप्येत तर्हि कथंचिदपि युद्धं न करणीयम् इति अस्ति नियमः। भूमिप्राप्तिनिमित्तं, मित्रप्राप्तिनिमित्तं, हिरण्यप्राप्तिनिमित्तं युद्धम्। इति किमपि न प्राप्नोति युद्धं न करणीयम्। यत्र न स्यात् बलं भूरि यत्र च स्यात् पराभव न तत्र मतिमान् युद्धं समुत्पाद्य समाचरेत्। यत्र न स्यात् बलं भूरि, अर्थात् यत्र भूरि फलं, यत्र महत् फलं न प्राप्नोति, यत्र च पराभवस्य संभावना अस्ति। यत्र फलं भूरि न प्राप्नोति यथा च स्यात् पराभवम्, यत्र च स्यात् पराभवम्, यत्र पराभवस्य शक्यता अस्ति तत्र मतिमान् युद्धं न कुर्यात्। तत्र बुद्धिमान् स्वयमेव युद्धम् उत्पाद्य न कुर्यात्, न तत्र मतिमान् युद्धं समुत्पाद्य समाचरेत्। युद्धं स्वयं न करोति। यदि प्राप्ति अस्ति किमपि तर्हि स्वयं युद्धं कर्तुं, युद्धम् उत्पाद्य करोति, अन्यथा स्वयं युद्धोत्पादनं न करणीयम्। शशकः वदति, स्वामिन् सत्यमिदं स्वभूमिहेतोः
अनन्त किमस्ति स्वभूमिहेतोः परिभवाच्च युध्यन्ते क्षत्रियाः। अर्थात् किमर्थं युद्धं कुर्वन्ति क्षत्रियाः? तत्र एवमस्ति, स्वभूम्याः निमित्तम्, अथवा किमस्ति परिभवाच्च, अर्थात् परिभवाच्च इत्युक्ते अपमानस्य प्रतीकारनिमित्तं। यदा अपमाननं भवति प्रतीकारनिमित्तं च युध्यन्ते क्षत्रियाः, युद्धं कुर्वन्ति। परं सः दुर्गाश्रयः इति, सः दुर्गाश्रयः स्यात्, अर्थात् दुर्गमाश्रित्य एव दुर्गः आवश्यकः युद्धनिमित्तं, परं सः दुर्गाश्रयः स्यात् इति। दुर्गाश्रयः नाम दुर्गस्य अन्ते भवति, यदा राज्ञः दुर्गं भवति खलु, तत्र तस्य राजभवनं, तस्य परितः मध्ये यः दुर्गः भवति, दुर्गाश्रयः भवति। दुर्गात् निष्क्रम्य वयं तेन विष्कम्पिताः, ततः दुर्गस्थः दुस्साध्यः भवति रिपुः इति अस्ति। अर्थात् दुर्गात् निष्क्रम्य ततः दुर्गस्थः दुस्साध्यः भवति। तत्र एवमस्ति, यः दुर्गे भवति, सः सिंहः इदानीं दुर्गम् आश्रितवान् अस्ति, भवान् चिन्तयतु इति वदति, तस्य कोपं वर्धयितुं वदति। सः दुर्गाश्रितः अस्ति, सः स्वस्थाने उपविशति, स्वस्थाने यः उपविशति दुर्गे, सः बलशाली भवति, बलवान् भवति, सः बलवान् भवति। दुर्गात् निष्क्रम्य यः युद्धं करोति सः किञ्चित् दुर्बलः भवति प्रायेण। तदेव वदति इदानीं सः सिंहः दुर्गम् आश्रितवान् अस्ति, दुर्गात् बहिः आगत्य सः अस्मान् अवरुद्धवान् अस्ति, अर्थात् इदानीं सः दुर्गात् बहिरागत्य अस्मान् विष्कम्पिताः, तेन विष्कम्पिताः। ततः दुर्गस्थः दुस्साध्यः भवति रिपुः। यदा रिपुः दुर्गे तिष्ठति तर्हि सः दुर्जयः भवति इति अस्ति। उक्तमस्ति, उक्तं च न गजानां सहस्रेण न च लक्षेण वाजिनां यत्कृत्यं साध्यते राज्ञां दुर्गेणैकेन यद्भवेत् इति। पश्यतु, दुर्गस्य महत्त्वं प्रतिपादयति अत्र। यदा दुर्गम् आश्रितः राजा कथं बलवान् भवति इति अत्र अन्यैः श्लोकैः पूर्णं तत्र एतदेव तत्र विवरणं करोति। न गजानां सहस्रेण न च लक्षेण वाजिनां तत्कृत्य साध्यते राज्ञा दुर्गेण एकेन यद्भवेत् इति। अर्थात् तत्र एवमस्ति, तत्र एकेन दुर्गेण यदा गजसहस्रेण वा लक्षवाजिनां वा भवतु साधयितुं यद् न शक्यते तत् केवलम् एकेन दुर्गेण तत् सम्पादयितुं शक्यते। शतमेकोऽपि सन्धत्ते प्राकारस्थो धनुर्धरः तस्मात् दुर्गं प्रशंसन्ति नीतिशास्त्रविचक्षणः इति। तत्र कथमस्ति, शतमेकोऽपि सन्धत्ते इति अस्ति। तत्र एकः केवलम् एकः शतमेकोऽपि सन्धत्ते प्राकारस्थो धनुर्धरः। एकः धनुर्धरः प्राकारस्थः भवति, सः किं कर्तुं शक्नोति? 100 लक्ष्याणि अपि सः भेत्तुं शक्नोति। तत्र 100 सः नाशयति, शतमेकोऽपि सन्तत्ते इति। तस्मात् दुर्गं प्रशंसन्ति, तस्मात् दुर्गस्य प्रशंसां कुर्वन्ति नीतिशास्त्रविचक्षणाः। तत्र एवमपि अस्ति, पुरा गुरो समादेशात् हिरण्यकशिपोर्भयात् चक्रेण विहितं दुर्गं प्रभावात् विश्वकर्मणः। यदा एका पुरातनकथा अपि अस्ति एवं, यदा एवमस्ति, गुरोः समादेशात् हिरण्यकशिपोः भयात् शक्रेण दुर्गं निर्मितवान् इन्द्रः भीतः जातः हिरण्यकशिपोः सकाशात्, दुर्गं कृत्वा तत्र उपविष्टः। यदा विश्वकर्मणः प्रभावात् दुर्गं कृत्वा तत्र उपविष्टः इति अस्ति। तेनापि च वरो दत्तः यस्य दुर्गं स भूपति विजयी स्यात् ततो भूमौ दुर्गाणि स्युः सहस्रशः इति। तस्मात् एक वरमेव अस्ति, यस्य राज्ञः समीपं दुर्गः अस्ति सः कीदृशः भवेत्, सः तु तस्य तु विजयं भवति सर्वत्र इति। एवं तत्र अग्रेपि तत्र एतदेव तत्र दुर्गविषय विवरणम् अस्ति। एतदेव अहम् एतत् केवलं दुर्गस्थमपि दर्शय तच्चौरं सिंह येन व्यापादयामि इति उक्त्वा
अहम् एतां कथामत्र समापयामि। इदानीम् अस्माकं समयः अपि अतीतः। तेन पूर्णम् अत्र एतद् विवरणमस्ति। श्लोकाः जातमात्रं न इत्यादि जातमात्रं नयः शत्रु रोगं च प्रशमं नयेत् महाबलोऽपि तेनैव वृद्धिं प्राप्य स हन्यते इति वदति। शत्रूणां हननं निश्चयेन करणीयं, तद् शीघ्रमेव करणीयं। रोगः शत्रुः च एवमस्ति। तत्र किमस्ति? जातमात्रे न यः शत्रु रोगं च प्रशमं नयेत् महाबलोऽपि तेनैव वृद्धिं प्राप्य स हन्यते। अर्थात् आरम्भे यदि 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 न करोति तर्हि किं भवति? अग्रे गत्वा रोगस्यापि शत्रोः अपि नाशः इति कष्टं भवेत् इति एतत् सर्वम् उक्त्वा सः एवम् अग्रे गच्छति। अग्रे गत्वा तत्र इदानीम् अन्तिम एतत् उपसंहारं कुर्मः कथायाः। एवमस्ति। भासुरकः आह, अन्य सर्वं तदेव अग्रे गच्छति। भासुरकः आह, ओ किं तव अनेन व्यापारेण दर्शय मे तं दुर्गस्थम् अपि इति। अर्थात् इदानीम् अधिकं किमपि न वदतु, शीघ्रमेव तं दुर्गस्थं दर्शयतु इति। अथ शशकः आह, तर्हि आगच्छतु स्वामी, तर्हि आगच्छतु स्वामी इति एवमुक्त्वा अग्रे व्यवस्थितः। ततश्च तेन आगच्छता यः कूपः दृष्टः अभूत् तमेव कूपमासाद्य भासुरकमाह। तत्र यदा प्रत्यागतः तत्र पार्श्वे कूपः दृष्टः, तत्र कूपं दृष्ट्वा तत्र एवं तत्र गत्वा तत्र दर्शितवान्। भासुरकमाह, स्वामी कस्ते प्रतापं सोढुं समर्थः, अर्थात् भवान् तस्य प्रतापं सोढुं समर्थः वा इति पृच्छति सः। पृच्छति, अनन्तरं वदति, त्वां दृष्ट्वा दूरतो चौरसिंहः प्रविष्टः स्वदुर्गम् इति। पश्यतु, अरे कः भवतः प्रतापं सोढुं शक्नोति? कः भवतः प्रतापं सोढुं शक्नोति? त्वां दृष्ट्वा दूरतः अपि चौरसिंहः प्रविष्टः स्वदुर्गं प्रति इति। सः उपायं कथयति। पश्यतु कथं करोति। भवन्तं दूरतः दृष्ट्वा सः चौरसिंहः किं कृतवान्? स्वदुर्गं प्रविष्टः। तद् आगच्छ, येन दर्शयामि इति वदति। इदानीं भवान् आगच्छतु, अहं भवन्तं दर्शयामि इति। भासुरकः आह, दर्शय मे दुर्गम्। अरे तस्य दुर्गं दर्शयतु। तदनु दर्शितः तेन कूपः। किं दर्शितः? दुर्गम् इत्युक्त्वा तत्र कूपं दर्शितवान्। ततः सोऽपि मूर्खः सिंहः कूपमध्ये आत्मप्रतिबिम्बं जलमध्यगतं दृष्ट्वा सिंहनादं मुमोच। सः मूर्खः सिंहः किं कृतवान्? कूपमध्ये आत्मप्रतिबिम्बं जलमध्यगतं दृष्टवान्। तत्र तस्यैव प्रतिबिम्बं दृष्टवान्। सः कोपेन सिंहनादं मुमोच, तत्र सिंहनादं कृतवान्। ततः स्वाभाविकं कूपः, ततः प्रतिशब्दः आगतः, तस्य द्विगुणिततरः शब्दः उपरि आगतः। ततः प्रतिशब्देन कूपमध्यात् द्विगुणतरः नादः समुत्थितः। अथ तेन तं शत्रुं मत्वा आत्मानं तस्य उपरि प्रक्षिप्य प्राणाः परित्यक्ताः। अर्थात् एतत् दृष्ट्वा तस्य कोपेन सह तत्र कूर्दनं कृतवान् कूपे। तेन तं शत्रुं मत्वा आत्मानं तस्य उपरि प्रक्षिप्य तस्य आक्रमणं करोमि इति मत्वा अन्तः कूर्दितवान्। तर्हि तेन सः प्राणाः परित्यक्ताः। शशकोऽपि हृष्टमनाः सर्वमृगान् आनन्द्य तैः प्रशस्यमानः यथा सुखं तत्र वने निवसति स्म। अतः अहं ब्रवीमि तस्य बुद्धिबलम् इति। अर्थात् प्रथमश्लोकः। तेन कारणेन सः दमनकः वदति, पश्यतु, यदा वयम् आरम्भे तत्र सूत्ररूपेण एतं श्लोकं वयं दृष्टवन्तः। किं श्लोकं तदुक्त्वा वयं पश्यतु कः श्लोकः? एषः श्लोकः। यस्य बुद्धिबलं तस्य निर्बुद्धेस्तु कुतो बलं, वने सिंहो मदोन्मत्त शशकेन निपातितः इति। तत्र शशकेन तत्र किमस्ति? मदोन्मत्तः सिंहः निपातितः इति। इदानीम् एषा कथा अत्र समाप्ता अस्ति। कर्णकदमनकयोः मध्ये चर्चा अग्रे अनुवर्तेत।
अग्रिमे रविवासरे। अस्तु मधुकर। हरिः ओं, धन्यवादः महोदय। वस्तुतः श्रुतपूर्वा कथा एषा सर्वैः बाल्यकाले पाठ्यपुस्तकेषु एषा कथा श्रुता वर्तते, अतः एषा कथा न अवगता एतादृशं किमपि नास्ति। तथापि पुनः संस्कृतेन एतां कथां पुनः श्रुत्वा बहु आनन्दः मनसि जातः। सा एव कथा पुनः एतस्याः कथायाः मूलं रूपं किम्, अस्मात् कुतः एषा कथा आगता अस्ति अस्माकं पाठ्यपुस्तकेषु, एतं मूलं ज्ञात्वा पुनः शतगुणितः आनन्दः भवति इति। अतः एतदर्थम् अहं पुनः आह्वयामि। रविवासरे वयं सर्वे पुनः मिलामः। मन्दविसर्पिणी मत्कुणकथा इति भवति अग्रिमसप्ताहे। किमपि कथं वयम् आनन्देन कुर्मः। इदानीं प्रार्थनया अहं वर्गस्य विरामं करोमि। महोदय, विजय कुमार महोदयस्य वाग्धारायाः प्रभावः एव वयं सर्वे मुदिताः। अहं किञ्चित् एकं निवेदनं सर्वेभ्यः करोमि। यतः यदि सर्वेषां मुखं